कुरु त्वं विस्तारं क्षितिधरपथे पार्वती निजात् नितम्भाताच्छिद्या त्वयि हरणरूपेण निददे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणतिकटिनाभ्यां गिरिसुते विधिघ्ने जानुभ्यां विभुतकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्गेते विषमविशिखो भाटमकृता यदग्रे दृश्यन्ते दशशरफला पादयुगली नकाग्रज्जद्मानः सुरमकुटशानैकनिशिताः श्रुतीनां मूर्धानो ददति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोपाध्यं पातः पशुपतिजटा जूटतटिनी ययोर्लाक्षा लक्ष्मीः अरुणहरि चूडामणिरुचिः नमो वाकं भ्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदपि हननाय सृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रा स्थलनमत पैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरातन्तः शल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वानैः किलिकिलितमीशानरिपुना हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किं पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमटी कर्परतुलां कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदादाय न्यस्तं दृशति दया मानेन मनसा नकैर्नाकश्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डीचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशिम् अमन्दं सौन्दर्या प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्परनताम् पदन्यासक्रीडा परिचयमिवारब्धु मनसः
स्थलं तस्ते केलं भवनकलहं सा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररनिता चलाता चक्षाणां चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छाया कपटघटिता प्रच्छतपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरे शृङ्गारो रस इव दृशां दोक्तिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे भृशं तन्वी मध्ये पृथुररसिझारोहविषये जगत्त्रातुं शम्भोः जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्वद्भोगिना प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातिरन्तः पुरमसि ततस्वच्चरणयोः सपर्या मर्यादा तरलकरणा नाम सुलभा तथा ह्येते नीताः शतमकमुखा सिद्धिमतुलां तव त्वारोपान्ता स्थितिभिरनिमाध्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः त्रिश्रियो देव्यः को वा न भवति पथिकैरपि धनैः महादेवं हित्वा तव सति सती नामचरमे कुजाभ्यामासङ्गः कुरुवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणी मागमविदो हरेः पत्नीं पद्मां हरसहचरी मद्रितनयां तुरीया कापि त्वां दुरधिगमनिसीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कदय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्नेजनजलं प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो फलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधि सौहित्यकरणं त्वदीयाभिर्वाक्भिः तव जननि वाचां स्तुतिरियां त्वदीयाभिर्वाक्भिः तव जननि वाचां स्तुतिरियं त्वदीयाभिर्वाक्भिः तव जननि वाचां स्तुतिरियम् ओं श्री शंकर भगवत्पादादि विरचिता इति सौन्दर्यलहरी संपूर्णम्।